ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். இன்று செவ்வாய்க்கிழமையுடன் மாத சிவராத்திரியும் இணைந்துள்ளது. நாம் ஆதிசங்கரர் அருளிய சிவ புஜங்கம் மற்றும் பவானி புஜங்கம் சொல்லலாம். யார் ஒருவர் பக்தியுடன் இந்த ஸ்தோத்திரத்தை சொல்லியோ அல்லது கேட்டோ நாகாபரணனான சம்புவை அம்மை அப்பனை வணங்குகிறாரோ அவர்கள் தீர்க்க ஆயுள், ஆரோக்கியம், ஐஸ்வர்யம், சத் சந்தான பேறு ஆகிய நற்பலன்களை பெறுவர். கடும் ரோகம், கஷ்டங்கள் விலகும், மரண பயம் நீங்கும். இறுதியில் அவர்கள் இதயத்தில் வாசம் செய்யும் ஈசனையே அடைவர். அதாவது இறுதியில் சிவலோகமும் பெறுவார்கள் என்பதாக பல ஸ்ருதி கொண்டு அமைந்துள்ளது. இன்று செவ்வாய்க்கிழமை நாம் பவானி புஜங்கமும் சேர்த்து சொல்லலாம். இதில் திருமணம் கைகூட பெரியவா சொன்ன ஸ்லோகமும் அடங்கியுள்ளது. இதை பக்தி ஸ்ரத்தையுடன் சொல்பவர் கேட்பவர்க்கு அன்னை பவானி தடைகளையெல்லாம் விளக்குகிறாள். உயர் பதவியையும் பெரும் செல்வத்தையும் சகல பேறுகளையும் அஷ்டமா சித்திகளையும் தந்து அருள் புரிகிறாள். இதை சொல்பவர்க்கு சர்வ சித்தியும் உண்டாகும். அத்துடன் இறுதியில் முக்தியையும் அருள்வாள். யார் ஒருவர் பவானி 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 என்று மும்முறை சொல்கிறாரோ அவருக்கு எங்கிருந்தும் எதன் மூலமும் துன்பமோ பயமோ மோகமோ ஏற்படாது என்பதாக இந்த ஸ்தோத்திர பல ஸ்ருதி சொல்கிறது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ சிவபுஜங்க ஸ்தோத்திரம். கலத்தானகண்டம் மிலத்பிருங்கஷண்டம் சலச்சாருஷுண்டம் ஜகத்ராணசௌண்டம் கணதந்த காண்டம் விபத்பங்கச்சண்டம் சிவப்ரேமபிண்டம் பஜே வக்ரதுண்டம் அநாத்யந்தமாத்யம் பரம் தத்வமர்த்தம் சிதாகாரமேகம் துரியம் த்வமேயம் ஹரிப்ரஹ்ம மிருக்யம் பரப்ரஹ்ம ரூபம் மனோவாகதீதம் மகசைவமீடே ஸ்வசக்த்யாதிசக்த்யந்த சிம்ஹாசனஸ்தம் மனோஹாரி சர்வாங்க ரத்னோருபூஷம் ஜட்டாஹீந்து கங்காஸ்தி ஷம்யாகமௌலிம் பராசக்திமித்ரம் நுமः பஞ்சவக்த்ரம் சிவேஷான தத்பூருஷா கோரவாமாதிபிः பஞ்சபிர்ஹ்ருன் முகை ஷட்பிரங்கைः அனௌபம்ய ஷட்த்ரிம்சதம் தத்வவித்யாமதீதம் பரம் த்வாம் கதம் வேத்தி கோவா பிரவால பிரவாக பிரபாஷோணமர்தம் மருத்வன் மணிஸ்ரீ மகஷ்யாமமர்தம் குணஸ்யூதமேதத்வபுஷைவமந்த ஸ்மராமி ஸ்மராபத்தி சம்பத்தி ஹேதோஹ ஸ்வசேவா சமாயாத தேவா சுரேந்திரா நமன் மௌலி மந்தார மாலாபிஷிக்தம் நமஸ்யாமி சம்போ பதாம்போருகம் தே பவாம்போதிபோதம் பவானி விபாவ்யம் ஜகநாத மன்னாத கௌரி சநாத பிரபன்னானுகம்பின் விபன்னார்த்திஹாரின் மகஸ்தோ மமூர்த்தி சமஸ்தைகபந்தோ நமஸ்தே நமஸ்தே புனஸ்தே நமோஸ்து விரூபாக்ஷ விஸ்வேஷ விஸ்வாதிதேவத்ரயீ மூல சம்போ சிவத்ரம்பகத்வம் பிரசீத ஸ்மரத்ராஹி பஷ்யாவமுக்தியை க்ஷமாம் பிராப்னுஹி த்யக்ஷ மாம் ரக்ஷ மோதாத் மகாதேவ தேவேஷ தேவாதிதேவ ஸ்மராரே புராரே யமாரே ஹரேதி ப்ருவாண ஸ்மரிஷ்யாமி பக்த்யா பவந்தம் ததோ மே தயாசீல தேவ பிரசீத त्वदन्यः शरण्यः प्रपन्नस्य नेति प्रसीद स्मरन्नेव हन्यास्तु दैन्यम् न चेते भवेद्भक्तवात्सल्यहानिस्ततो मे दयाळु सदा सन्निधेहि अयं दानकालस्त्वहं दानपात्रं भवानेव दाता त्वदन्यं न याचे भवद्भक्तिमेव स्थिरां देहि मह्यं कृपाशील शम्भो कृतार्थोऽस्मि तस्मात् पशुं वेत्सि चेन्मां तमेवाधिरूढः कलङ्कीति वा मूर्ध्नि दत्से तमेव द्विजिह्वः पुनः सोऽपि ते कण्ठभूषा त्वदङ्गीकृता सर्वेऽपि धन्याः न शक्नोमि कर्तुं परद्रोहलेशं कथं प्रीयसे त्वं न जाने गिरीश। तथा हि प्रसन्नोऽसि कस्यापि कान्तासु तद्रोहिणो वा पितृद्रोहिणो वा। स्तुतिं ध्यानमर्चां यथावद्विधातुं भजन्नप्यजानन् महेशावलम्बे। त्रसन्तं सुतं त्रातुमग्रे मृकण्डोर्यमप्राणनिर्वापनं त्वत्पदाब्जम्। शिरोदृष्टिहृद्रोगशूलप्रमेहज्वरार्षो जरायक्ष्म हिक्काभिषार्तान्। त्वमाद्यो भिषग्भेषजं भस्म शम्भो त्वमुल्लाघयास्मान् वपुर्लाघवाय। दरिद्रोऽस्मि भद्रोऽस्मि भग्नोऽस्मि दूये विष्णोऽस्मि सन्नोऽस्मि खिन्नोऽस्मि चाहम्। भवान् प्राणिनामन्तरात्मासि शम्भो ममादिं न वेसि प्रभो रक्ष मां त्वम्। त्वदक्ष्णोः कटाक्षः पतेत्र्यक्ष यत्र क्षणं क्ष्मा च लक्ष्मी स्वयं तं वृणाते। किरीटस्फुरच्चामरच्छत्रमाला कलाची गजक्षौ मभूषा विशेषैः। भवान्यै भवायापि मात्रे च पित्रे मृडान्यै मृडायाप्यगग्न्यै मकग्ने। शिवाङ्ग्यै शिवाङ्गाय कुर्मः शिवायै शिवायाम्बिकायै नमस्त्र्यम्बकाय। भवद्गौरवं मल्लघुत्वं विदित्वा प्रभो रक्ष कारुण्य दृष्ट्यानुगम्मां। शिवात्मानुभावस्तु तावक्षमोहं स्वशक्त्या कृतं मे परादं क्षमस्व। यदा कर्णरन्ध्रं व्रजेत् कालवाहद्विषत्कण्ठघण्टा गणात् कारणादः। वृषादिशमारुह्य देवौपवाह्यं तदा वत्समाभिरिति प्रीणयत्वम्। यदा दारुणा भाषणा भीषणा मे भविष्यन्त्युपान्ते कृतान्तस्य दूताः। तदा मन्मनस्त्वत्पदाम्बोरुहस्तं कथं निश्चलं स्यान्नमस्तेऽस्तु शम्भो। यदा दुर्निवारव्यतोऽहं शयानो लुटन्निःश्वसन्निःसृता व्यक्तवाणिः। तदा जह्नुकन्या जलालङ्कृतं ते जटामण्डलं मन्मनो मन्दिरं स्यात्। यदा पुत्रमित्रादयो मत्सकाशे रुदन्त्यस्य हा कीदृशीयं दशेति। तदा देवदेवेश गौरीश शम्भो नमस्ते शिवात्येत्यजस्रं ब्रवाणि। यदा पश्यता मामसौ वेति नास्मानयं श्वासयेवेति वाचो भवेयुः। तदा भूतिभूषं भुजङ्गावनदं पुरारे भवन्तं स्फुटं भावयेयम्। यदा यातना देहसन्देहवाही भवेतात्मदेहेन मोहो महान् मे। तदाकाशशीतांशु सङ्काशमीश स्मरारे वपुस्ते नमस्ते स्मराणि। यदा पारमच्चायमस्तानमद्भिर्जनैर्वा विहीनं गमिष्यामि मार्गम्। तदा तं निरुन्दन् कृतान्तस्य मार्गं महादेव मह्यं मनोज्ञं प्रयच्छ। यदा रौरवादिस्मरन्नेव भीत्या व्रजां यत्र मोहं महादेव घोरम्। तदा मामहो नाथ कस्तारयिष्यत्यनाथं पराधीनमर्देन्तु मौळे। यदा श्वेतपत्रायतालङ्घ्य शक्ते कृतान्तात् भयं भक्तवात्सल्यभावात्। तदा पाहि मां पार्वती वल्लभान्यं न पश्यामि पातारमेतादृशं मे। इदानीमिदानीं मृतिर्मे भवित्रीत्यहो सन्ततं चिन्तया पीडितोऽस्मि। कथं नाम मा भून्मृतौ भीतिरेषा नमस्ते गतीनां गते नीलकण्ठ। अमर्यादमेवाहमाबालवृद्धं हरन्तं कृतान्तं समीक्ष्यास्मि भीतः। मृतौ तावकाङ्घ्र्यब्ज दिव्यप्रसादाद् भवानी पते निर्भयोऽहं भवानी। जरा जन्म गर्भादिवासादि दुःखान्यसह्याणि जह्यां जगन्नाथ देव। भवन्तं विना मे गतिर्नैव शम्भो दयालो न जागर्ति किं वा दयाते। शिवायेति शब्दो नमः पूर्व एष स्मरन् मुक्तिकृन्मृत्युहा तत्त्ववाची। महेशानमागान्मनस्थो वचस्तः सदा मह्यमेतत् प्रदानं प्रयच्छ। त्वमप्यम्ब मां पश्य शीतांशुमौलिप्रिये भेषजं त्वं भवव्याधिशान्तौ। बहुक्लेशभाजं पदाम्बोजपोते भवाब्धौ निमग्नं नयस्वाद्यपारम्। अनुद्यल्ललाटाक्षि वह्नि प्ररोहैरवामस्फुरच्चारुवामोरुशोभैः। अनङ्गभ्रमद्भोगिभूषा विशेषैरचन्द्राद्रचूडैरलं देवतैर्नः। अकण्ठे कलङ्कादनङ्गे भुजङ्गादपाणौ कपालाद पालेन लाक्षात्। अमौलौ शशङ्कादवामे कलत्रादहं देवमन्यं न मन्ये न मन्ये। महादेव शम्भो गिरीश त्रिशूलिं स्वदीयं समस्तं विभातीति यस्मात्। शिवादन्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम्। यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन्यदेकान्तमन्ते। सकर्मादिहीनः स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम्। किरीटे निशेषो ललाटे हुताशो भुजे भोगिराजो गले कालिमा च। तनौ कामिनी यस्य तत्तुल्यदेवं न जाने न जाने न जाने न जाने। अनेन स्तवेनादरादम्बिकेशं परां भक्तिमासाद्य यं ये नमन्ति। मृतौ निर्भयास्ते जनास्तं भजन्ते हृदम्बोजमध्ये सदासीनमीशम्। भुजङ्गप्रिया कल्पशम्भो मयैवं भुजङ्गप्रयातेन वृत्तेन क्लृप्तम्। नरस्तोत्रमेतत् पठित्वोरुभक्त्या सुपुत्रायुरारोग्यम् ऐश्वर्यमेति। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत्पूज्यपाद शिष्यस्य श्रीमच्छङ्कर भगवत्पादकृतौ श्री शिवभुजङ्ग स्तोत्रं सम्पूर्णम्। श्री भवानी भुजङ्ग प्रयात स्तोत्रम्। श्री गणेशाय नमः। षडाधार पङ्केरुहान्तर्विराजत् सुषुम्नान्तरालेति तेजोल्लसन्ति। सुधामण्डलं द्रावयन्तीं पिबन्तीं सुधामूर्तिमीडे चिदानन्दरूपाम्। ज्वलत्कोटिबालार्कभासारुणाङ्गीं सुलावण्यशृङ्गारशोभाभिरामां। महापद्मकिञ्जल्कमध्ये विराजत् त्रिकोणे निषण्णां भजे श्रीभवानी। वणत्किङ्किनीनूपुरोद्भासि रत्नप्रभालीड लाक्षार्द्रपादाब्जयुग्मम्। अजेशाच्युताद्यै सुरैः सेव्यमानं महादेवि मन्मूर्ध्नि ते भावयामि। सुषोणाम्बराबद्ध नीवी विराजन् महारत्नकाञ्ची कलापं नितम्बम्। स्फुरद्दक्षिणावर्तनाभिञ्च तिस्रो वलीरम्यते रोमराजिं भजेऽहम्। लसद्वृत्तमुत्तुङ्गमाणिक्यकुम्भोपमश्रीस्तनद्वन्द्वमम्बाम्बुजाक्षी। भजे दुग्धपूर्णाभिरामं तवेदं महाकारदीप्तं सदा प्रस्नुतास्यम्। शिरीषप्रसूनोल्लसद्बाहुदण्डै ज्वलद्बाणकोदण्डपाशाङ्कुशैश्च चलत्कङ्कणोदारकेयूरभूषो ज्वलद्भिर्लसन्तीं भजे श्रीभवानी। शरत्पूर्णचन्द्रप्रभापूर्णबिम्बाधरस्मेरवक्त्रारविन्दां सुशान्तं सुरत्नावलीहारताटङ्कशोभां महासुप्रसन्नां भजे श्रीभवानी। सुनासापुटं सुन्दरभ्रूललाटं तवैष्टश्रियं दानदक्षं कटाक्षं ललाटे लसद्गन्धकस्तूरिभूषं स्फुरच्छ्रीमुखाम्बोजमीडे हमम्ब। चलत्कुन्तलातर्भ्रमद्भृङ्गवृन्दां गणस्निग्धदम्मिल्लभूषोज्ज्वलन्तीं स्फुरन्मौलिमाणिक्यमध्येन्दुरेखा विलासोल्लसद्दिव्यमूर्धानमीडे। इति श्रीभवानी स्वरूपं तदेवं प्रपञ्चात् परं चातिसूक्ष्मं प्रसन्नम्। स्फुरत्वं बबिम्बस्य मे हृत्सरोजे सदा वाङ्मयं सर्वतेजोमयं च। गणेशाभिमुख्याखिलैः शक्तिवृन्दैर्वृतां वै स्फुरच्चक्रराजोल्लसन्ति परां राजराजेश्वरि त्रैपुरि त्वां शिवाङ्कोपरिस्थां शिवां भावयामि। त्वमर्कस्त्वमिन्दुस्त्वमग्निस्त्वमापस्त्वमाकाशभूवायवस्त्वं महत्त्वं त्वदन्यो न कश्चित् प्रपञ्चोऽस्ति सर्वं त्वमानन्दसंवित्स्वरूपां भजेऽहम्। श्रुतीनामगम्ये सुवेदागमज्ञा महिम्नो न जानन्ति पारं तवाम्ब। स्तुतिं कर्तुमिच्छामि ते त्वं भवानि क्षमस्वेदमत्र प्रमुग्धः किलाहम्। गुरुस्त्वं शिवस्त्वं च शक्तिस्त्वमेव त्वमेवासि माता पिता च त्वमेव। त्वमेवासि विद्या त्वमेवासि बन्धु गतिर्मे मतिर्देवि सर्वं त्वमेव। शरण्ये वरेण्ये सुकारुण्यमूर्ते हिरण्योदराद्यैरगण्ये सुपुण्ये भवारण्यभीतेश मां पाहि भद्रे नमस्ते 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 भवानी। शरण्ये वरेण्ये सुकारुण्यमूर्ते हिरण्योदराद्यैरगण्ये सुपुण्ये भवारण्यभीतेश मां पाहि भद्रे नमस्ते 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 भवानी। इति मां महच्छ्री भवानी भुजङ्गं स्तुतिं यः पठेद्भक्तियुक्तश्च तस्मै स्वकीयं पदं शाश्वतं वेदसारं श्रियं चाष्टसिद्धिं भवानी ददाति। भवानी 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 त्रिवारम् उदारं मुदा सर्वदा ये जपन्ति न शोको न मोहो न पापं न भीतिः कदाचित् कथञ्चित् कुतश्चित् जनानाम्। इति श्रीमच्छङ्कराचार्यविरचितं श्री भवानी भुजङ्गप्रयात स्तोत्रम्। श्री गुरुभ्यो नमः।